वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशो मूर्तमिव अतितृष्णः। सः दिलीपः नन्दिनीस्तन्यं नन्दिन्याः धेनोः कामधेनोः पुत्र्याः स्तन्यं स्तनभवं क्षीरं सद्वत्सलः सम्यक् वत्सलः प्रजासु सद्वत्सलः प्रजासु वात्सल्यभावपूर्णः प्रजाः सर्वाः वत्साः इव पश्यति। सः सद्वत्सलः अनिन्दितात्मा निन्दित स्वभावः नास्ति। तस्य स्वभावं केऽपि न निन्दन्ति। तस्य स्वभावं सर्वेपि इच्छन्ति। अतः आनन्दितात्मा अगर्वितस्वभावः सद्वत्सलः सत्सु वात्सल्यं करोति समीचीनं वात्सल्यं धारयति प्रजासु। वत्सहुतावशेषं नन्दिनीस्तन्यं वत्सहुत अवशेषं वत्सावशेषं हुतावशेषं पूर्वम् उक्तवान् खलु। वत्सस्य कृते प्रथमं ददामि अनन्तरं हुत होमस्य होमकृते अपि ददामि। इति अनन्तरं उक्तवान् गुरोः आज्ञां पालयित्वा एव अहं स्वीकरोमि इति पूर्वम् उक्तवान् खलु। तथैव वत्सहुतावशेषं तत् स्तन्यं नन्दिन्याः स्तनं वसिष्ठेन कृताभ्यनुज्ञः तृतीयं वसिष्ठेन अभ्यनुज्ञां प्राप्तवान्। वसिष्ठेन कृता अभ्यनुज्ञा यस्य सः वसिष्ठेन कृताभ्यनुज्ञः। कृताभ्यनुज्ञः मूर्तमिव शुभ्रं यशः। तत् क्षीरं कथमस्ति इत्युक्ते तदीयमेव यशः इव वर्तते। तस्य कीर्तिरिव अस्ति। दिलीपमहाराजस्य कीर्तिः यथा वर्तते तत् जलमपि तथा क्षीरमपि तथा अस्ति। स्वच्छं शुभ्रं यशः कलङ्करहिता कीर्तिः अकलङ्ककीर्तिः। ज्ञातम्? आं महोदय। शुभ्रं यशः तत् मूर्तमिव मूर्तिमत् कीर्तिरिव। तत् मूर्तिर्भाकीर्तिव कीर्तिरेव क्षीररूपं प्राप्नोति। तस्य कीर्तिरेव मूर्तिं प्राप्नोति क्षीरमूर्तिं प्राप्नोति। अतः तथा तादृशं तत् यशः इव शुभ्रं विद्यमानं तत् क्षीरम् अतितृष्णः कदा पिबामि कदा पिबामि कदा पिबामि इति तृष्णासहितः बहु क्षुधाशाली पिपासितः कदा पिबामि आतपे बहु चलित्वा जलं कुत्र अस्ति जलं कुत्र अस्ति इत्येवं। महोदय तृष्णः पिपासितः समानार्थकपदानि वा? तृष्णा अतितृष्णा तृष्णा पिपासा समानार्थकौ अतितृष्णा अतिपिपासा समानार्थकौ
अतितृष्णः अतिपिपासः समानार्थकौ। अतितृष्णावान् अतिपिपासावान् इति समानार्थकौ। एवं अस्तु महोदय। अतितृष्णः अतिपिपासितः। आम् अवगतं महोदय, धन्यवादः। पिबत् अपिबत् पपौ पीतवान्। पपौ पपतुः पपुः। पपिथ पपाथ पपथुः पप। पपौ पप पपिव पपिम। पपौ पपिव पपिम। पपिव पपिम। ज्ञातं वा? व्याख्यानं पठति वा? ता इति अनिन्दितात्मना अनिन्दितात्मा गर्हितः गर्वितः न। गर्हित एव अस्ति खलु, गार्हितः गाहित न, गर्हित एव। गर्हितस्वभावः, अनिन्दितात्मा अगर्हितस्वभावः। गर्हितात्मा गर्हितस्वभावः। निन्दितात्मा गर्हितस्वभावः। अनिन्दितात्मा अगर्हितस्वभावः। आम्। गर्हितं निन्दितं। सत्सु वत्सलः प्रेमवान् सद्वत्सलः। तत्सु वत्सलः प्रेमवान् सत्वत्सलः। सत्सु वत्सलः प्रेमवान् सद्वत्सलः। सत्सु सज्जनेषु प्रीतिमान्। सत्सु वत्सलः, सत्सु प्रीतिमान्, सज्जनेषु प्रेमवान्। सत्सु सत्सु वत्सां संभ्यां कामबले वत्सां साभ्यां कामबले इति लच् प्रत्ययः। वत्स अंसाभ्यां, वत्साभ्यां न। नूतन व्याकरणं पठामः। वत्स अंसाभ्यां। शृणोति वा? आं महोदय, शृणोति महोदय। वत्स अंसाभ्यां कामबले लच् प्रत्ययः। वसिष्ठेन कृताभ्यन् इत्युक्ते लट् प्रत्ययः कस्मिन् अर्थे? वदतु। लच् प्रत्ययः अत्र इदानीं वत्सलः खलु महोदय? कामे बलेन वत्सकामः इत्यर्थे, कामार्थे। वत्सकामः वत्सलः। हंसबलः हंसलः। हंस न हंस।
अंशबलः अंशः नाम भुजस्य अग्रभाग स्कन्धः एव अंशः एतत् भुजः अंशलः एवं पश्यतु मम बहु बलमस्ति महोदय। एवं अंशलः नाम अंशबलः एतत् वत्सकामः इति वत्सलः अंशबलः इति अंशलः वसिष्ठेन कृताभ्यनुज्ञः कृतानुमतिः स राजा प्राप्तानुमतिः इत्यर्थः अनुमतिः कृता अनुमतः अनुमतिः स्वीकृता स्वीकृत्वा अनुमतिः स्वीकृत्य स राजा वत्सस्य हुतस्य चावशेषं अवशेषं तेलुगु वचनं वदति सा एतत् अवशेषम् अवशेषं पीतहुतावशिष्टं पीतहुत अवशिष्टं नन्दिन्याः वत्सेन पीतम् अग्नौ हुतम् अवशिष्टम् इदानीम् अस्ति नन्दिन्याः स्तन्यं क्षीरम् शुभ्रं मूर्ति परिच्छिन्नं यशः मूर्तं शुभ्रं मूर्तं परिच्छिन्नं यश इव अतितृष्णाः सन्पपौ अतितृष्ण सन् पपौ अपिबत् अपात् ज्ञातं श्रूयते वा शनैः वचनेन आं श्रूयते महोदय। सन्देहः अस्ति वा पुनः पठ्यते वा महोदय एतत् अत्र पपौ अपि पा धातुः खलु महोदय आम् किं रूपं लिट् लिट् अस्तु महोदय लिट् नाम भूतकाले अपि च शुभ्रम् इत्युक्ते क्षीरं मङ्गलकरम् इति वा अथवा शुभ्रम् इत्युक्ते वर्णं क्षीरस्य वर्णं शुभ्रमिति वा महोदय तत्र यशसः विशेषणं शुभ्रमिति दिलीपस्य शुभ्रं यशः स्वच्छकीर्तिः क्षीरं सर्वदा स्वच्छमेव अस्तु महोदय गोः आगतं क्षीरं सर्वदा स्वच्छमेव भवति मातुः क्षीरं सर्वदा स्वच्छमेव भवति किन्तु कीर्तिरेव
एकवारं शुभ्रा एकवारम् अशुभ्रा भवति। किन्तु दिलीपस्य शुभ्रा कीर्तिः इव वर्तते। शुभ्रं यशः मूर्तिं धृतम् आकारं धृतं यशः एव क्षीरं तस्य कीर्तिरेव तस्य कीर्तिमेव सः शृणोति सर्वत्र। पपौ इत्युक्ते किं महोदय? तदानीं मया सम्यक् न श्रुतम्। पपौ इत्युक्ते अपिबत् इति वत्से उक्तम्। अपि भवति। अस्तु अस्तु महोदय। पीतवान्। आं महोदय वदतु। अवगतं वा? अवगतं आं महोदय। महोदय। आम् अनन्तरं तं कृपामृदुरवेक्ष्य भार्गवम् राघवस्खलितवीर्यमात्मनि स्वञ्च संहितममोघमाशुगम् व्याजहारहरसूनुसन्निभः। तं कृपामृदुरवेक्ष्य भार्गवम्। सः राघवः भार्गवं कृपामृदुः अवेक्ष्य। भार्गवः पूर्वम् अति कठिनदृशा दृष्टवान्, किन्तु रामः भार्गवं कथं दृष्टवान्? कृपामृदुर्वा अकृपामृदुर्वा? कृपामृदुर् भार्गवः वा महोदय? भार्गवः कथं दृष्टवान्? अकृपामृदुः एव दृष्टवान् महोदय। भार्गवः आम् रामं खलु महोदय भार्गवः कृपा नास्ति इति एव दृष्टवान्। भार्गवः अकृपं दृष्टवान्। अकृपम् आम्। रामस्तु कृपं सकृपं सकृपं सकृपं। सकृपम् आम् सकृपम्। कृपया सह यथा भवति तथा दृष्टवान्। स्खलितवीर्यमात्मनि भार्गवस्य वीर्यम् आत्मनि सर्वत्र अप्रतीपम् आसीत्। रामस्य विषये अप्रतिमं न जातम्। सर्वत्र विजयं प्राप्तवान् भार्गवः। रामसमीपे न। सप्रतीपम् अभवत्। स्वञ्च संहितम् अमोघमाशुगम् व्याजहारहरसूनुसन्निधः। हरसूनुसन्निभः। हरसूनुः इत्युक्ते सुब्रह्मण्यः महोदय? आम्, कुमारस्वामी समानः। आम् आम् महोदय। व्याख्यानं वदामि वा महोदय?
हाँ संहितम् तम् इति अमोघमाशुगं नोक्तम् अस्तु स्वं च संहितम् अमोघमाशुगम् आशुगं बाणम् अमोघम् आशुगं बाणं संहितं धनुषि योजितवान् बाणं धनुषि योजितवान् बाणं ज्ञातं वा शेर् करोतु धनुः स्वीकृत्य बाणं संयोज्य त्यक्तुं सिद्धः अस्ति रामः तं स्वं च न दृश्यते वा न दृश्यते महोदय धृति शेर् करोतु धृति आक्सिस् वक्तव्यमिति पृष्टवती रेकार्डिङ्ग् आक्सिस् वर्तते चेदेव अहम् एतत् कर्तुं शक्नोमि इति वदति अत्र तद् वा अहं भवत्याः होस्ट् करोमि भवती मीटिङ्ग् एण्ड् करोति वा आगतम् आं महोदय मीटिङ्ग् स्वं च स्टाप् आशुगम् करोतु अहं बहिः जातमि गमनं संहितं नाम धनुषि योजितम् अमोघं व्यर्थं न भवति तादृशं स्वम् आशुगं स्वबाणं भार्गवं स्खलितवीर्यम् आत्मनि स्खलितवीर्यं भार्गवं दृष्टवान् कृपामृदुः रामः दृष्ट्वा स्वयमेव पूर्वं बाणं संहितवान् हरसूनुसन्निभः कुमारस्वामी समानः अत्र अस्माकं समीपे कुमारस्वामी अस्ति पार्श्वे अतः कुमारस्वामी सन्निभः सः राघवः उक्तवान् अवगतं वा आं महोदय तर्हि पठतु वत्से व्याख्याम् धृति पठितुं शक्यते मम तम् इति हरसूनुसन्निभः स्कन्दसमः कृपामृद् राघवः आत्मनि विषये स्खलितवीर्यं कुण्ठितशक्तिं तं भार्गवं स्वं स्वकीयं संहितम् अमोघम् अशुगं बाणं च अवेक्ष्य व्याजहार बभाषे व्याजहार अवेक्ष्य नाम अवेक्ष इत्युक्ते पश्यति इति अवेक्ष्य वा अवेक्ष्य नाम दृष्ट्वा अस्तु महोदय अवगतं वा न ज्ञायते वा कुत्रचित् महोदय आगतं महोदय तर्हि वयं समापयामो वा सन्देहाः सन्ति वा आं महोदय
तर्हि सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओहो एतद्वा कारणम्। उल्टा जातं मम। एवम् अहमेव दोषी। महती जोशी, अहम दोषी। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। अवगतं वा? आं महोदय, धन्यवादः महोदय। पुनर्मिलामः। अवगतं महोदय। वत्से श्रुते धृते महोदय कृति श्रुति धृते कृति कृते कृते धृते शुभम भैया। धन्यवादः आं महोदय। महोदय, धन्यवादः महोदय। अच्छा।